सान्नित्यपृष्ठाङ्ग्रिश्रेणीश्वरी सर्वभूतानां स्वामिनन्दन ॐ एते गन्धवस्वं ॐ वैश्वदेवैतं भवस्वमासनं नमः। एते गन्धवस्वं पदासनं नमः। एते गन्धवस्वं पाद्यं नमः। हरिहरकं स्वाहा। हरिहरकं स्वाहा। धूपदीपमालार्थे सर्वाभरणार्थे गन्धवस्वयं ओम वनस्पति रसवर्णं मया निवेदितं भक्त्यां धूपयं प्रतिगज्यतां। ओम ओम सर्वदेवीर्विश्वेवापोऽन्तरीतहे सुन्दरभिः स्रवन्तनं आगच्छन्तु महाभागो श्राद्धकर्मणि दातुमहं। वत्ससूत्राय श्रीमद श्रीमान् तिलोत्तमानां निदन्ते आसनं सदां, तिलोत्तमानां निदन्ते पादासनं सदां, तिलोत्तमानां निदन्ते पाद्यं सदां, तिलोत्तमानां निदन्ते अर्घ्यदकं सदां, ଧୂପଦୀପମାଲ୍ୟାର୍ଥେ ସର୍ବାଭରଣାର୍ଥେ ଗନ୍ଧବସ୍ୱୟଂ ସଦାଂ। ତାଙ୍କ ଶାଶୁ ନାଁ ଲକ୍ଷ୍ମୀମଣିନାଂ ନିଦନ୍ତେ ଆସनं ସଦାଂ, ଲକ୍ଷ୍ମୀମଣିନାଂ ନିଦନ୍ତେ ପାଦାସनं ସଦାଂ, ଲକ୍ଷ୍ମୀମଣିନାଂ ନିଦନ୍ତେ ପାଦ୍ୟଂ ସଦାଂ, ଲକ୍ଷ୍ମୀମଣିନାଂ ନିଦନ୍ତେ ଅର୍ଘ୍ୟଦକଂ ସଦାଂ, ଧୂପଦୀପମାଲ୍ୟାର୍ଥେ ସର୍ବାଭରଣାର୍ଥେ ଗନ୍ଧବସ୍ୱୟଂ ସଦାଂ। वत्ससौत्रायी श्रीमद श्रीमान सावित्रीणां निदन्ते आसनं सदां, सावित्रीणां निदन्ते पादासनं सदां, सावित्रीणां निदन्ते पाद्यं सदां, सावित्रीणां निदन्ते अर्घ्यदकं सदां, धूपदीपमाल्यार्थे सर्वाभरणार्थे गन्धवस्वयं सदां। धूपटी बोले दियो। ओम वनस्पति रसवर्णं नाट्यासुमनोहरं मया निवेदितं भक्त्यां धूपयं प्रतिगज्यतां। কদলটা ছড়ে দিও। ফুল উঠে সেটা দিও, আগুন উঠে দিও, পানিটি হাতের ধরো। त्वमेव माता च पिता त्वमेव त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। एष मातृलोकायो विद्यं सदां विद्यार्थे धूपदीपमाल्यार्थे सर्वाभरणार्थे गन्धपुष्पयं सदां। ଆସ ଟିକେ ବନ୍ଦାପନା କରିଦେବ। ଆସ, କୁଆଡ଼େ ଗଲ? ବସ। ସେଇପଟକୁ ଆସ। आपहिष्टानुर्भवस्तानुर्वाहतनमहिरणाय चक्षुषि युव शिव तमरस तस्य वाजित्यहनस त्रिहिपमात्र तस्मारं हयाय जीर्णधवापधन यधाचन ध्रुपमादिपमोच्चान सुनस्वात्मराजेण चन्द्रस्य महत्पुण्यं पवित्रम् आपनासनम् आपदा हरते नित्यं लक्ष्मीर्वसतिः सर्वदा। ओम समय उनिद्र नीलकान्ते पीताम्बर कौस्तुभकण्ठौ संराजीव पुत्रादतुर्नेत्रं हयोस्सारवेणुधरं मुरारि वैशधवायितं समर्पयामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। एते गन्धवस्वयं स्वधान्। दीपटा चन्द्र करी ओम प्रतिपदसि प्रतिपदत्वां नृपदतिं नृपदत्वां तेजसि तेजसत्वां सम्प्रदतिं सम्प्रदत्वां। ओम प्रतिपदसि प्रतिपदत्वां नृपदतिं नृपदत्वां तेजसि तेजसत्वां सम्प्रदतिं सम्प्रदत्वां। ছুঁই দিয়েছে, রকে দিয়েছে। বুঝে শ্বাস করছে না। କେବଳ ଖାଲି ଫଟୋ ଉଠେଇବା କଥା, ଆଉ କିଛି ନାହିଁ, କିଛି କାମ ବାମ ନାହିଁ। କିସ କାମ କରିବ? ଫଟୋ ଉଠେଇବା ଖାଲି। ହଁ, ଆଉ କିସ କାମ କରିବ? ତୋତେ କାଖେଇ କାଖେଇ ଦିନ ସାରା ସେ ଦୋକାନରେ ବସିଲେ ଜଣା ପଡିବ କାମ କିଛି। ତୁ ଜାଣି ଦୋକାନରେ ବସୁ, ମୁଁ ତାକୁ ଯୋଉ ଟୁପୁ ଗଛ, ତୁ ଦୋକାନରେ ବସୁ, ମତେ ସେ କହୁଛୁ।